ఓం శ్రీ సూర్యదేవాయ సూర్యదేవాయనమ సూర్యదేవుని యొక్క ఈ స్తోత్రాన్ని పఠించడం వల్ల అనారోగ్య సమస్యలతో బాధపడుతున్న వారు ఆరోగ్యవంతులవుతారు కష్టాలనేవి దరిచేరవు శత్రుబాధలు రోగబాధలు గ్రహబాధలు తొలగిపోయి జీవితం తేజవంతమవుతుంది భక్తితో శ్రద్ధతో ఈ స్తోత్రాన్ని పఠించండి చాలు ముందుగా ఈ వీడియోకి ఒక లైక్ చేసి నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి శ్రీ ఆదిత్య హృదయం సవిత్రి జగదీక జగత్ ప్రసూతి స్థితి నాశహేతవే త్రయీమయాయ త్రిగుణాత్మ దారిణే విరించి నారాయణ శంకరాత్మనే ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्या भ्रवीध्रामम् अगस्त्यो भगवान् ऋषिः राम राममहाभाहो शृणुगुह्यं सनातनं येन सर्वा नरेन्वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयश्वा भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येषा तेजश्रीरश्मिभावनः एष देवासुरागणान् लोकान्पाति गवस्तिभिः एष ब्रह्म च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो दनदः कालो यमः सोमो ह्यपां पितरो वासवः साध्या ह्यश्विनौ मरुतो मनुः वायुर्वह्नि प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः गगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरीतादिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुः त्वष्टा मार्ताण्डकोऽशुमान् हिरण्यगर्भशिशिरः तपनो भास्करो रविः अग्निगर्भोधितेः पुत्रः शङ्कः शिशिरनाशनः व्योमनाथास्तमो भेदे घनावृष्टिरपामित्रः विन्द्यवीतिप्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गळः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी नमोस्तुते नमः पूर्वाय गिरये पश्चिमाय नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे बास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोज्ञाय हिमग्नाय शत्रुज्ञाय मितात्मने कृतज्ञाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिज्ञाय रवये लोकसाक्षिणे नाशयत्येष वैभूतं तदेवासृजति प्रभुः पायत्येषा तपत्येषा वर्षत्येषा गवस्तिभिः एष सप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं ये च फलं चैवनिहोतॄणां वेदाश्चक्रतवश्चैव क्रतोनं फलमेव च यानि कृत्यानि लोकेषु सर्व एषा रविः प्रभुः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् ववशीधति राघव पूजयस्वै देवदेवं जगत्पतिम् एतत् जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगामाचयतागतम् एतच्छ्रुत्वा महातेजः नष्टशोकोऽभवत्तदा धारयामास सुप्रीतः राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाया समुपागमत् सर्वयत्नेन महता वदेतस्यादृतोऽभवत् अदरविरवधनिरिक्ष रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपतिसंक्षयं विदित्वा सुरगणमध्यगतो वचत्स्वरिति इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे पञ्चाधिकशततमः स्वर्गः इति श्री आदित्यहृदयम् సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి ఓం నమో సూర్యదేవాయ నమ అని కామెంట్ చేయండి